ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायाम् अग्नधीरानुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम्। कुम्भोद्भूतिः सम्भृतः क्रोधभारः स्तब्धात्मा त्वं हस्ति भूयं भजेति शक्त्वा तैनं प्रत्यगात् सोऽपि लेभे त्वत्स्मृतिव्यक्तिधन्यम्। दुग्धाम्भोधेर्मध्यभाजित्रिकूटे क्रीडन् शैले यूथपूयौ वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां पुत्रनोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदान प्रजानन् कदाचित् शैलप्रान्ते घर्मकान्तः सरस्यां यूथैः सार्धं त्वत्प्रणुन्नोभिरेमे हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि शान्तिदोषि स्वकानाम् त्वत्सेवाया वैभवाद्विरोधम् युध्यन्तन्तौ वत्सराणां सहस्रम् प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यौ व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन् निर्विशेषात्मनिष्ठम् स्तोत्रं श्रेष्ठं सोऽन्वगादीत् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् साक्षारूढः प्रेक्षितो भूपुरस्तात् हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यौ व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतद्वृत्तं त्वाञ्च माञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनन्तेन सार्धं गतस्त्वं धिष्ण्यौ विष्णो पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनम् दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रम् काक्षान्तिस्त्वदितरदेवतांशजानाम् शापेन प्रतितजरेथ निर्जरेन्द्रे देवेष्वप्यसुरदितेषु निष्प्रभेषु शर्वाद्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरन्तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिम्
पीयूषं परिमथतेति पर्यसास्त्वम् सन्धानन् कृतवति दानवैः सुरौघे मन्थानन् नयति मदेन मन्दराद्रिम् भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वौ विनिहितवान् पयः पयोधौ आधायद्भृतमथ वासुकिवरत्राम् पातोधौ विनिहित सर्वबीजजाले प्रारब्धे मथनविदौ सुरासुरैस्तैः व्याजत्वं भुजगमुखे करोत्सुरारीन् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषि कमटतनुं कठोरपृष्ठाम् वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्बोदेः कुहरगतेन वश्मणा त्वम् निर्मग्नन् क्षितिधरनाथ मुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेतुर्दृढमिह सम्मदेन सर्वे आविश्यद्विदयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्दामभ्रमणजवोन्नमद्गिरीन्द्रन्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्तानुनुवुरुपत्तपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात्तव किल देववारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भाम्यद्भुतिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्णसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् इति श्रीमन्नारायणीये क्षीराब्धिमथने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ अष्टाविंशतितमं दशकम् अमृतमथने कालकूटाद्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं च गरलन्तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमतत्सु सुरासुरेषु जाता सुरभिस्तामृषिशून्यथा स्त्रिधामन् अयरत्नमभूतते भरत्नम् धृतश्चाप्सरसः सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य या विलोलः सकलोऽपि स्पृहया बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकाव्यतारी सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपातिमुग्धत्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्ताममरादयोन्वभूषन् वर्णस्रजमात्तभृङ्गनादां ददति सा कुचकुम्भमन्दयाना पदशिञ्जितमञ्जुनूपुरा त्वां कलितव्रीलविलासमाससाद गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान्
अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला पुरसा तरसा ममानितैनां भुवनानां जननीमनन्यभावाम् त्वदुरो विलसत्तदीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहन विभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हरमारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कालकूटाद्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टाविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ एकोनत्रिंशत्तमं दशकम् देवानाममृतोपलब्धिप्रकारवर्णनम् उद्गच्छतस्तव करादमृतं हरस्सु दैत्येषु दानशरणाद् ननु नीय देवान् सद्यस्तिरोदति तदेव भवत्प्रभावात् उद्यत्स्वयूथ्यकलहादिति च बभूवुः श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वम् पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामित्यारूढरा राघविवशानभियोच याचतो मून् का त्वं मृगाक्षि विभजस्य सुधामिमामित्यारूढरागविवशानभियाचतो मून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसिता न तानीः मोदात् सुधा कलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेव दैत्याः लीलाविलासगतिभिः समदा सुधाताम् अस्मास्वियं प्रणयनित्यसुरेषु तेषु जोषं स्थिते स्वतः समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्या स्वर्भानुमर्धपरिपीतसुधव्यलावीः त्वत्तः सुधाहरणयोग्यफलं परेषु दत्त्वा कते त्वयि सुरैः खलु ते व्यगृह्णन् घोरे तमूर्च्छति रणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमह्याविरासीः त्वं कालनेमि मथमालिमुखान् जघन्त शक्रो जघान बलिजम्भवलान् सपाकान् शुष्कार्द्रदुष्करवधेन मुचौ चलूने धेनेन नारदगिरा न्यरुणोरणन्त्वम् योषा वपुर्धनुजमोहनमाहितन्ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समन् गिरिजया च गतः पदन्ते स्तुत्वा ब्रवीदमिमतं त्वमथो तिरोधाः आरामसीमनि च कन्दुकघातलीला लोलायमाननयनां कमनीं मनोज्ञाम् त्वामेष वीक्ष विगलद्वसनां मनो भूवेगादनङ्गरिपुरङ्गसमालिलिङ्ग भूयोऽपि विद्रुतवतीमुपधाव्य देवः वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै
तत्तादृशस्त्वमववात निकेतनाथ इति श्रीमन्नारायणीये देवानाममृतोपलब्धिप्रकारवर्णनं नाम एकोनत्रिंशत्तमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ त्रिंशत्तमं दशकं वामनावतारवर्णनम्। शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीन सुरान् त्रिलोकीं चक्रे वशे स तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशाददितिर्विषण्णा तरं काश्यपन् निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि प्रयो व्रताख्यं साद्वादशाहमचरत् त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयम् गोप्यम् अदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा प्रासूत च प्रकट वैष्णव दिव्यरूपम् साद्वादशे श्रवण पुण्यदिने भवन्तम् पुण्याश्रमन्तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततुर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः पितृभ्यां त्वं तत्क्षणे पटुतमौ वटुरूपमाथाः तावत् प्रजापतिमुखैरुपनीयमौञ्जी दण्डाजिनाक्षवलयादिभिरर्च्यमानः देदीप्यमानवपुरीश कृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भावि महिमोचित गौरवं प्राक् व्यावृण्वतेव धरणिं चलयन्नयासीः छत्रं परोष्मतिरनार्थमिवाददानः दण्डं च दानवजनेष्विव सन्निधातुम् तान् नर्मदोत्तरतटे हयमेधशालाम् आसेदुषित्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनु सनत्कुमारः योगीनुकोऽयमिति शुक्रमुखैश्च शङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्य रूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिनिज्य पादौ तत्तोऽयमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोऽनुतदिदन्दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यम् सत्त्वौ विभो गुरुपुरालय पालयेथाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम त्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ एकत्रिंशत्तमं दशकं बलिदर्पहरणवर्णनम् प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नजितरचयन्नञ्जलिं सञ्जगाद मत्तः किन्ते समभिलषितौ विप्रसूनो वद त्वम्
वित्तं भक्तं भवनमवनिर्वापि सर्वं प्रदास्ये कामक्षीणां बलिगिरमुपाकन्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासि तत्त्वम् सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मान्त्रिपदमिह कियाचसे बालिशस्त्वं सर्वां भूमिवृणु किममुनेत्यालपत्वां सदृप्यन् यस्मात् दर्पात् त्रिपदपरिपूर्त्य क्षमः क्षेपवादान् बन्धन् चासावगमदतदर्पोऽपि गाढोपशान्तैः पादत्रय्या यदि न मुदितो विष्टपर्णापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामे ततोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणार्थम् मामादेयं हरिरयमिति व्यक्तमेव बुभाषे याचत्येवै यदि स भगवान् पूर्णकामोऽस्मि सोऽहम् दास्याम्येव स्थिरमिति वदन् काव्यशक्तोऽपि दैत्यः विन्ध्यावल्या निददयितया तत्तपाध्याय तुभ्यम् चित्रं चित्रं सकलमपि स प्रार्पयत्तोय पूर्वम् निस्सन्देहं दितिकुलपतौ द्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुरुषयः सामराः पुष्पवर्षम् दिव्यं रूपं तव च तदिदं पश्यताौ विश्वभाजाम् उच्चैरुच्चैररुदधवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैरसि च दपुनाद्यज्जलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुननुते खेचरैरुत्सवेऽस्मिन् भेरीन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायौ वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः पाशैर्बद्धं पतगतिना दैत्यमुच्चैरवादीः तातीयीकन्दिशते मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पौ वदन्तम् प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वाम् दर्पोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिन्तम् विप्रैः सन्तानितमखवरः पाहि वातालयेषा इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम एकत्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम् पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखावृतेषु वेदेष्वदित्सः किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलादिभर्तुः नदीजले तर्पयदस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यता कश्चन बालमीनः क्षिप्तञ्जले त्वां चकितौ विलोक्य निन्येऽम्बुपात्रेण मुनिस्वगेहम् स्वल्पैरहोभिः कलशीं च कूपम्
वापिं सरश्चानशिषे विभो त्वं योगप्रभावाद्भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पति दृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिन् युद्घूर्णमानश्चरणय्ययौ त्वाम् धरान् त्वदादेशकवीमवाप्तां नौरूपिणीमारुरुहस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् झषाकृतिं योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरनिम्बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवित् प्रस्थाप्य सत्यव्रतभूमिपन्तम् वैवस्वताख्यम् अनुमादधानः क्रोधादयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यान् निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनन्नाम द्वात्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।